यस्याभवद्भक्तजनार्तिहन्तु पितृत्वमन्येष्वविचार्यतोर्न स्तम्भेऽवतारस्तमनन्यलभ्यं लक्ष्मीन्द्रसिंहं शरणं प्रपद्ये अहोबिले गारुडशैलमध्ये कृपावघात्कल्पितसन्निधानम् लक्ष्म्या समालिङ्गितवामभावं लक्ष्मीन्द्रसिंहं शरणं प्रपद्ये अहो वीर्यमहो शौर्यमहो बाहुपराक्रमः नारसिंहः परं दैवम् अहो बलमहोऽभिलम् अहोबिले गारुडशैलमध्ये कृपावघात्कल्पितसन्निधानम् लक्ष्म्या समालिङ्गितवामभावं लक्ष्मीनृसिंहं शरणं प्रपद्ये पक्षीन्द्रं पोत्रिसंज्ञं जलनिधितनया सङ्गीतं योगसंज्ञम् कारञ्जं क्षेत्रवर्यं फलिजफलिजयं छत्रपूर्वं वटं च ज्वालाख्यं भार्गवाख्यं भगवदभिमतं भावितुं योगिवर्यैः पुण्यं त्वत्पावनाख्यं हृदि सकलयदाहं कल्पते सत्फलाय भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राहिदं यदायुः स्वस्ति न इन्द्रो वृद्धश्रमिः ॐ शान्ति शान्ति यज्ञेर्वेदाध्यासन्ति देवास्तुति भवन्तो महान्तो निगृह्णन्तु ॐ नमस्तदसे नमस्तदसस्पदये नमः सखीनां रोगाणां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रदश श्रीभूमिनीला अमृतवल्ली चञ्चुलक्ष्मीनायिका समेत श्रीज्वालानृसिंहस्वामिनः श्रीप्रह्लादवरदस्वामिनाश्च महामन्त्र धन्वन्त्री महामन्त्र श्रीसूक्त पुरुषसूक्त जपहोमकर्मं कर्तुं योग्यदा सिद्धिरिति भवन्तः महान्तः अनुगृह्णन्तु निषद्यां गुणसम्पदां शरणं भवभीतानां सदगोपमुनीश्वरं वेदान्तदेशिकयतीन्द्रकटाक्षलब्धदय्यन्तधारमणवद्य गुणं बुधाग्र्यं नारायणाख्य यतिदुर्यकृपाभिषिक्तं श्रीरङ्गनाथ यतिजयकरमाश्रयामः गुरुभ्यस्तद्गुरुभ्यश्च नमो वागमधीमहे गृणीमहे च तत्रात्यौ दम्पती जगदाम्पति स्वशेषभूतेन मया श्रीः सर्वपरिच्छदैः विदातुं प्रीतमात्मानं देवः प्रक्रमते स्वयं शुक्लां भरधरं विष्णुं सखिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य ज्वरदवक्त्राद्याः पारिषद्याः परःसदं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये हरिः ॐ तत् श्रीगोविन्द गोविन्द गोविन्द अस्य श्रीभगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलौयुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यवहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये हे विलम्बिनाम संवत्सरे उत्तरायणे हे मन्तऋतौ मकरमासे कृष्णपक्षे सप्तम षष्ट्यां शुभतिथौ वासरः भौमवासर चित्रानक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुणविशेषणविशिष्टायाम् अस्यां षष्ट्यां शुभतिथौ श्रीभगवदाज्ञया श्रीमन्नारायणप्रीत्यर्थम् अस्य श्रीदेवदेवस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रियपदे पुरुषोत्तमस्य अघटितघटना अनेकदिव्यावतारस्य अस्मिन् क्षेत्रे भक्तसंरक्षणार्थं ध्रुवकौतुकयागश्रवणपरिवेरादि पञ्चविग्रहैः अर्चारुदानसिंहस्वामिनः श्रीभूमिनीला अमृतवल्ली गोदादेवी समेतस्य श्रीप्रह्लादवरदस्वामिनाश्च ईशद पञ्चदशसहस्र स्वातीमहोत्सवाङ्ग लक्ष्मीनृसिंहमहामन्त्र सुदर्शनमहामन्त्र धन्वन्त्रीमहामन्त्र
Shri Sukta, Purusha Sukta, Yava Homa Karma, Atyam, Aspin, Grame, Jambal Dinne, Grame, Vasinaha, Sarvesham, Nusimha Bhakta Jananam, Kshemastaidya, Daidya, Vidya Vijaya Irarogya, Aishwarya Vidyattam, Loka Kshema Artham, Rajya Rashtra Vivudyattam, Satchatwarim Se Patte Murta Vishikta Nam, Asmadajarya Bada Nam, Srimad Vedamarga Pudikta Banajarya, Paramahamsa Parivrajagajarya, Sarvadantra Swadantro Bhajavedanta Jarya, Sri Bhagavad Raman Yadhistanta Nidharana Sarvahuma, Sri Vanchadahova Sri Ranganada Yadindra, Mahadesikana Maneka Jadumatya Vrta Yogida Nishtana Siddhyattam, Lakshmi Nusumma Swaminaha Prithyattam, Nirvahikana Swati Mahotsava, Kamiti Sarvesham Bhakta Janana, Krishna Kamyat Siddhyattam, Sarvabhita Siddhyattam, Sarvabhita Siddhyattam, Samasta Mangala Bhakyattam, Lakshmi Nusumma Swaminaha Divya Kadatra Siddhyattam, Lakshmi Nusumma Swaminaha Prithyattam, Siddhyattam Mishra Kamyat Siddhyattam, Sarvabhita Siddhyattam, Sarvarita Santyattam, Samasta Mangala Bhakyattam, Lakshmi Nusumma Swaminaha Divya Kadatra Siddhyattam, Lakshmi Nusumma Swaminaha Prithyattam, Yebihi Sri Vaishnavaihi Brahmanai Sahayena, Yatha Sakti Lakshmi Nusumma Mahamantra Sudarsana Janmantri Mahamantra, Sri Sokta, Purusha Sokta, Japa Homa Karma Karishye, Adau Vishwaksena Aradhanam Karishye.
व्याख्या वर्णस्वर मात्रा बलम साम संतान सीक्षाध्याय पंच दिद्यात्मम् सत्यं वद धर्मं चरा आचार्यान्म प्रमदः मां सत्यान्न प्रमदितव्यम् ओम भूतेन प्रमदितव्यम् एव पितृकार्याभ्याम् न प्रमदितम् तद्धितवः वेदादौ स्वरप्रोक्तो वेदान्तेज प्रतिष्ठितः
प्राकृतिक वीरता।